पञ्चशरशास्त्रबोधन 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 परमाचार्येण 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 दृष्टिपातेन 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 परमाचार्येण दृष्टिपातेन परमाचार्येण दृष्टिपातेन परमाचार्येण दृष्टिपातेन पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काञ्ची सीम्नि कुमारी काञ्ची सीम्नि कुमारी काचन मोहयति काचन मोहयति काचन मोहयति कामजेतारम् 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 काचन मोहयति कामजेतारम् काचन मोहयति कामजेतारम् काचन मोहयति कामजेतारम् काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् काञ्ची सीम्नि कुमारी काचन मोहयति कामजेतारम् काञ्ची सीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया परया काञ्चीपुरया परया काञ्चीपुरया पर्वतपर्याय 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 पीनकुचभरया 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 पर्वतपर्याय पीनकुचभरया पर्वतपर्याय पीनकुचभरया पर्वतपर्याय पीनकुचभरया परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया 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 पङ्कजसब्रह्मचारिलोचनया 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 परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया परया काञ्चीपुरया
पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यं इन्दुमौलेः ऐश्वर्यमिन्दुमौलेः ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति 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 काञ्चिमध्यगतम् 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 ऐश्वर्यं इन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् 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 ऐदम्पर्यं चकास्ति निगमानाम् ऐन्दम्पर्यं चकास्ति निगमानाम् ऐदम्पर्यं चकास्ति निगमानाम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् ऐश्वर्यं इन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृति काञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् श्रुतकम्पासीमानम् श्रितकम्पासीमानम् श्रितकम्पासीमानम् शिथिलितपरमशिव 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 धैर्यमहिमानम् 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 शिथिलितपरमशिव धैर्यमहिमानम् शिथिलितपरमशिव धैर्यमहिमानम् शिथिलितपरमशिव धैर्यमहिमानम् श्रुतकम्पासीमानम् शिथिलितपरमशिव धैर्यमहिमानम् श्रितकम्पासीमानम् शिथिलितपरमशिव धैर्यमहिमानम् श्रितकम्पासीमानम् शिथिलितपरमशिव धैर्यमहिमानम् कलये पाटलिमानम् कलये पाटलिमानम्
कलये पाटलिमानं कंचन कंचुकित कंचन कंचुकित कंचन कंचुकित भुवन भूमानं भुवन भूमानं भुवन भूमानं कंचन कंचुकित भुवन भूमानं कंचन कंचुकित भुवन भूमानं कंचन कंचुकित भुवन भूमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानं श्रुतकम्पासीमानं शिथिलित परमशिवधैर्यमहिमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानं श्रुतकम्पासीमानं शिथिलित परमशिवधैर्यमहिमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानं श्रुतकम्पासीमानं शिथिलित परमशिवधैर्यमहिमानं कलये पाटलिमानं कंचन कंचुकित भुवन भूमानम् आदृतकाञ्चीनिलयाम् आधृतकाञ्चीनिलयाम् आधृतकाञ्चीनिलयाम् आध्याम् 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 आरूढयौवनाटोपाम् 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 आध्याम् आरूढयौवनाटोपाम् आध्याम् आरूढयौवनाटोपाम् आध्याम् आरूढयौवनाटोपाम् आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आगमवतं सकलिकाम् आगमवतं सकलिकाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे आनन्दाद्वैतकन्दलीं वन्दे आनन्दाद्वैतकन्दलीं वन्दे आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दद्वैतकन्दलीं वन्दे आधृतकाञ्चीनिलयाम् आध्याम् आरूढयौवनाटोपाम् आगमवतं सकलिकाम्
आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभर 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 शृङ्गारितम् आश्रयामि काञ्चिगतम् शृङ्गारितम् आश्रयामि काञ्चिगतम् शृङ्गारितम् आश्रयामि काञ्चिगतम् तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगदम् तुङ्गाभिराम कुचभर तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् गङ्गाधरपरतन्त्रम् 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 शृङ्गाराद्वैततन्त्र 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 सिद्धान्तम् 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 शृङ्गाराद्वैततन्त्रसिद्धान्तम् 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 गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम् तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतम् गङ्गाधरपरतन्त्रम् शृङ्गाराद्वैततन्त्रसिद्धान्तम्। प्रभ्यो नमः हरिः ओम्।